अशीतिवर्षपर्यन्तम् अयं जीवति इति। तत्र पुण्यातिशय्यत् कश्चित् योगिपुरुषः असम्प्रज्ञातसमाधिम् आरुह्य तिष्ठति, तदा असम्प्रज्ञातसमाधौ सः यदि 5 वर्षपर्यन्तं स्थितः अस्ति तर्हि तस्य 80 वर्षेषु तत् 5 वर्षाणि यानि सन्ति तानि अत्र रक्षितानि भवन्ति। विश्वामित्रमुनिः महाभारते वर्ण्यते 35,000 सततं ध्यानमग्नः इत्युच्यते। 35,000 तत्र शास्त्रे इत्थमेव समाधानम्। असम्प्रज्ञात अवस्थां यदा प्राप्य तिष्ठति तदा न जाग्रदवस्था न स्वप्नः नापि निद्रा, तस्मादेव तत्र आयुषः गणना न भवति, यतोहि तत्र कालः नास्ति। यदा कालप्रवाहः अनुभूयते तदा आयुषः क्षयोप्यनुभूयते। एवं कथा अस्ति, कश्चित् बौद्धभिक्षुः ध्यानमग्नः न सः शिष्यमुक्तवान् जलम् आनयतु इति। जलम् आनयितुं शिष्यः गतवान्। किञ्चित् दूरमासीत् जलस्थानं, किञ्चित् दूरं गत्वा सः जलम् आनेष्यति। तावत्पर्यन्तं मया किं कर्तव्यं, कालयापनं न कर्तव्यम् इति कृत्वा सः किञ्चित् ध्यानं करोमि इति ध्यानम् आरब्धवान्। यदा ध्यानम् आरब्धवान् तदा सः असम्प्रज्ञातसमाधिम् आरूढः। असम्प्रज्ञातसमाधिम् आरूढः शिष्यः कलशेन जलम् आनीय तत्र स्थापयति, पिबतु इति प्रार्थयति, किन्तु सः न गृह्णाति। शिष्यः 1 वर्षपर्यन्तं तत्र स्थितवान्, गुरुः न उत्तिष्ठति। ततः परं शिष्यः गृहं गतवान्। एतत् किमपि मिस्टेक् अस्ति, अत्र योग्यं किमपि नास्ति, अहं गच्छामि इति कृत्वा बहु दीर्घकालादनन्तरं सः सम्प्रज्ञातसमाधितः बहिरागतवान्। तदा जलं कुत्र, शिष्यः कुत्र इति पृच्छति। किमपि तत्र नासीत्। तर्हि सः असम्प्रज्ञातसमाधेः आरोहणसमये यदिच्छया आसीत् तदिच्छया पुनरारम्भः जायते इत्यर्थः। असम्प्रज्ञातसमाधौ देशः कालः विषयः एते परिच्छेदकारकाः सन्ति खलु। देशः कालः विषयः ते अस्माकं परिच्छेदं सीमां जनयन्ति, ते तत्र न सन्ति इत्युच्यते। तस्मात् किमपि न सम्प्रज्ञ, अतः सर्ववृत्तिप्रत्यस्तमये इति भाष्यकारः लिखति। तस्य परं वैराग्यम् उपायः, तादृशस्य समाधेः मार्गः कः, उपायः कः, साधनमार्गः कः इति चेत् तत् परं वैराग्यम्। द्वितीयतः वर्णितम् अत्र वैराग्यं यदस्ति तत् वशीकारसंज्ञा इति प्रथमं वर्णितं वैराग्यं, तदनन्तरं वर्णितमस्ति गुणवैतृष्ण्यम् इति। तद्वैराग्यं परवैराग्यं। परवैराग्यम् अस्य उपायः इत्यर्थः। सालम्बनो हि अभ्यासः तत्साधनाय न कल्पते इति विरामप्रत्ययः निर्वस्तुकः आलम्बनी क्रियते। सत्यं। सालम्बनः अभ्यासः, सालम्बनः अभ्यासः कुत्र तिष्ठति इति सालम्बनः अभ्यासः सम्प्रज्ञातसमाधौ तिष्ठति। यत्किञ्चित् आलम्बनं तत्र अस्ति सः सालम्बन अभ्यासः। सालम्बन अभ्यासेन असम्प्रज्ञातसमाधेर्लाभो न भवति। तेन कारणेन निर्वस्तुकः, सकलविषयरहितः, विषयशून्यः, विषयवर्जितः विरामप्रत्ययः अर्थात् परवैराग्यम्
अत्यंत विरक्तावस्था, विरक्तेः पराकाष्ठायां सः परमहंसः इत्युच्यते। परमहंस पारिव्राज्यम् इत्यस्ति। सन्यासे चतुष्टयमुच्यते खलु, ज्ञायते वा? कुटीचकः, बहूदकः, हंसः, परमहंसः इति। कुटौ चकास्ति इति कुटीचकः, कुत्रचित् कुटीरं मठं वा किञ्चित् आश्रयस्थानं निर्माय तत्रैव अभ्यासं करोति यः, सः कुटीचकः। एकत्रैव स्थित्वा योगाभ्यासं करोति विरक्तो भूत्वा, सः कुटीचकः। बहूदकः नाम तीर्थक्षेत्रम् अटति, मासपर्यन्तं काश्यां तिष्ठति, तदनन्तरम् अयोध्यां गच्छति, तदनन्तरं प्रयागं गच्छति, एवम् एकत्र कुत्रचित् स्थिरो न भवति। बहूदकः। अटाट्यः इत्युच्यते। अटाट्यः इति शब्दः अस्ति खलु, अटाट्यः सर्वदा एव अटति। तदनन्तरं हंसः, ततोपि उन्नतः सः हंसः। हंसावस्थायां सः सकलविध अभ्यासं त्यक्त्वा केवलं ध्याननिष्ठो भवति। बाह्याभ्यासः कोऽपि न तिष्ठति तस्य। भाषणं, गमनं, श्रवणम् इत्यादि किमपि न तिष्ठति। ध्यानमग्नः। परमहंसः उन्मत्तो भवति। बालोन्मत्त पिशाच वेष वेष वेषाय इति दत्तात्रेय स्वामिनां वर्णना अस्ति। बालवत्, उन्मत्तवत्, पिशाचवत्। अर्थात् तस्य बाह्यप्रज्ञा एव न तिष्ठति, तस्य देहः केवलं चलति, तस्य भोजनादिकार्यमपि सः न करोति। अन्ये भोजयन्ति चेत् सः भुङ्क्ते, अन्यथा न भुङ्क्ते। किन्तु भगवान् कीदृशः अस्ति, तादृशं भोजयति। स्वयं न भुङ्क्ते सः। अनाथो देवरक्षकः एवमुच्यते खलु। अनाथो देवरक्षकः। यः अनाथः अस्ति तस्य रक्षकः देवः। देवः रक्षकः यस्य, सः देवरक्षकः। देवरक्षकः नाम देवस्य रक्षकः इति न अर्थः। अनाथ एव देवस्य रक्षकः इति तु न अर्थः। देवः रक्षकः यस्य। सः अत्यन्त विरक्तः। सः तादृश समाधिं शीघ्रं प्राप्नोति। अत्यन्तं तत् तीव्रं वैराग्यं, देहभावस्यापि विस्मरणमेतत्। स च अर्थशून्यः। पश्यतु, स च अर्थशून्यः। अर्थः नाम विषयः। विषयशून्यः अयम् असम्प्रज्ञातः समाधिः। तदभ्यासपूर्वं चित्तं निरालम्बनम् अभावप्राप्तम् इव भवति इत्येषः निर्बीजसमाधिः असम्प्रज्ञातः। तदभ्यासपूर्वं चित्तम् अर्थात् परवैराग्यपूर्वकं साधितं यत् चित्तं, तत् चित्तं निरालम्बनं भवति। यत्किंचित् आलम्बनरहितं भवति। यत्किंचित् आलम्बनं तत्र न तिष्ठति। अत एव तत् अभावप्राप्तम् इव भवति। अभावप्राप्तमिव नाम तस्य चित्तस्य एव अस्तित्वं नास्ति इत्येवं भवति। अभावप्राप्तम् इव भवति इति एषः निर्बीजः समाधिः। निर्बीजसमाधिः अयम् इति वदति। निर्बीजसमाधिर्नाम यत्र संस्कारः कार्यं न उत्पादयति। संस्कारः स्थितोपि सः व्यर्थः एव, कार्यं न करोति। बीजमस्ति किन्तु कार्यं न उत्पादयति चेत्
अंकुरं न जनयति चेत् तत् अबीजमिव न बीजम्। सः असंप्रज्ञातसमाधिः। एते सर्वे समाधयः योगशास्त्रे वर्णितः, अन्यत्र तथा न श्रूयन्ते। वेदान्ते तु समाधिः इति शब्देन तु स्वरूपमेव तत्। समाधिः इति शब्दः एकाग्रता एकनिष्ठता इत्यर्थेपि प्रयुक्तः अस्ति वेदान्ते। गीताग्रन्थे अस्ति वा समाधिः? अस्ति। गीताग्रन्थे अस्ति समाधौ अचला बुद्धिः तदा योगमवाप्स्यसि इत्यस्ति। तत्र तावदेव अस्ति श्रवणं मननं निदिध्यासनम् इत्येव प्रक्रिया। निदिध्यासनप्रक्रियायाः सूक्ष्मस्तराः एते। निदिध्यासनं नाम किं? श्रुतस्य अर्थस्य कार्यरूपेण सम्प्रति तस्य अनुष्ठानं निदिध्यासनं तत्। सामान्यतया अस्माकम् आयुः श्रवणमात्रे एव गच्छति। साधनचतुष्टयम् इति यदस्ति तत् अस्मत्तः दूरे तिष्ठति। यतोहि नित्यानित्यवस्तुविवेकः कदा सम्यक् भवति इति चेत् श्रवणं सम्यक् भवति चेत् भवति। श्रवणं मननं द्वयमपि सम्यक् भवेत्। श्रवणं मननं यावत्पर्यन्तम् अस्ति तावत्पर्यन्तं बुद्धेः तत्र परिपाकस्य कालः। मननकाले श्रवणापेक्षा तिष्ठति। श्रवणमपि मननसापेक्षमेव, अन्यथा श्रवणं व्यर्थम्। श्रवणं मननं द्वयमपि आवश्यकमस्ति। श्रवणं मननं यदा सम्यक् जायते तदा नित्यानित्यवस्तुविवेकः अवश्यं सिद्धो भवति। किन्तु अस्माकं किम् अस्ति? वार्धक्यपर्यन्तम् अध्ययने रुचि। इत्र किम् अस्ति, इत्र किम् अस्ति। नित्यानित्यवस्तुविवेक एव न जातः। नित्यानित्यवस्तुविवेकः सम्यक् तिष्ठति चेदेव इहामुत्र फलभोगविरागः अपि सिद्धो भवति। वैराग्यम् आत्मानात्मविवेककारणात् आगच्छेत्, अन्यथा आगच्छति चेत् तत् फेक् वैराग्यम्। बहूनाम् एवं भवति। अन्यस्मात् कारणात् आगच्छति तदा तत् किञ्चित् समयानन्तरं गच्छति, किञ्चित् तत् टेम्परेचर् वर्धते, पुनः टेम्परेचर् गच्छति, गतम्। आत्मानात्मविवेककारणात् आगच्छति। अतः तत् प्रथमम् उक्तम्। आत्मानात्मविवेकस्य आरम्भः श्रवणात्। श्रवणं मननं ततः परं निदिध्यासनम् इत्युक्तं। निश्चयेन ध्यातव्यः आत्मा वा अरे द्रष्टव्य श्रोतव्यो मंतव्यो निदिध्यासितव्यो इति मन्त्रः अस्ति छन्दो बृहदारण्यके। आत्मा वा अरे द्रष्टव्यः, द्रष्टव्यः नाम साक्षात् कर्तव्यः। तर्हि आत्मसाक्षात्कारः कर्तव्यः इत्यर्थः। आत्मसाक्षात्कारः कर्तव्यः इति अयम् अर्थः, अयं कर्तव्यरूपी अर्थः। तर्हि कथं कर्तव्यमिति इदानीं तस्य साधनं बोधयति। साधनं तत्र साधनत्रयमस्ति, श्रवणं मननं निदिध्यासनं। द्रष्टव्यश्चेत् तर्हि सः पूर्वं श्रोतव्यः, परं मन्तव्यः, तदनन्तरं निदिध्यासितव्यः। द्रष्टव्यः, श्रोतव्यो, मन्तव्यो, निदिध्यासितव्यः। निदिध्यासनप्रक्रियायाम् एतत् सर्वं भवति। योगस्य आरम्भादनन्तरं पुनः योगः यदा आरभ्यते तदनन्तरं पुनः ग्रन्थाध्ययनं नास्ति। तन्न भवति, न करोति, कोऽपि न करोति, प्राक्टिकल् नास्ति तत्। कश्चित् जनः स्विम्मिङ्ग् कर्तुं गैड् दृष्टवान्, पुस्तकं किम् अस्ति इति, एवं कर्तव्यं, बाहु एवं भवेत्, एवं भवेत्। ततः परं किञ्चित् अभ्यासं कृत्वा स्विम्मिङ्ग् कर्तुं यदा आरभते तदनन्तरं गैड् न पश्यति सः। एवमेव एतत्
एवं निर्बीजः अत्र भवति असंप्रज्ञातसमाधिः इति वदति। श्रवणं मननं निदिध्यासनमिति अन्तिमं यदस्ति तस्य अवान्तरशाखाः अत्र समाधिः असंप्रज्ञातसमाधिः इत्यादि शब्देन व्यवह्रियन्ते। इदानीं वदति स खलु अयं द्विविधः उपायप्रत्ययो भवप्रत्ययश्च तत्र उपायप्रत्ययो योगिनां भवति। असंप्रज्ञातसमाधिः द्विविधः। असंप्रज्ञातसमाधिः द्विविधः। एकः उपायप्रत्ययः, अन्यः भवप्रत्ययः। उपायप्रत्ययः नाम उपायकारणात् प्राप्तः उपायप्रत्ययः। उपायः नाम कः? उपायः नाम अभ्यासः वैराग्यम्। तर्हि अभ्यासेन वैराग्येण प्राप्तः असंप्रज्ञातः समाधिः उपायप्रत्ययः असंप्रज्ञातसमाधिः। अभ्यासेन वैराग्येण च प्राप्तः असंप्रज्ञातसमाधिः सः उपायप्रत्ययः। प्रत्ययः नाम कारणम्। उपायः एव कारणम्। अभ्यासः वैराग्यञ्च कारणमस्ति यस्य समाधेः सः समाधिः उपायप्रत्ययः समाधिः स च असंप्रज्ञातसमाधिः। उपायप्रत्ययः। द्वितीयः प्रकारः भवप्रत्ययः। भवप्रत्ययः नाम जन्मकारणकः। जन्म एव कारणमस्ति यस्य समाधेः उत्पत्तौ सः समाधिः भवप्रत्ययः। यस्य समाधेः आविर्भावे जन्म कारणमस्ति, वैराग्यादिकं कारणं नास्ति, सः भवप्रत्ययः। उपायप्रत्ययः असंप्रज्ञातसमाधिः केषां भवति इति चेत् योगिनां भवति, योगाभ्यासिनां भवति। भवप्रत्ययसमाधिः केषां भवति इति चेत् वदति, सूत्रेण वदति। भवप्रत्ययो विदेह प्रकृतिलयानाम्। भवप्रत्ययः विदेह प्रकृतिलयानाम्। भवः प्रत्ययः कारणं। भवः नाम जन्म, प्रत्ययः कारणं। भवप्रत्ययः अर्थात् जन्मकारणकः, जन्महेतुकः असंप्रज्ञातसमाधिः विदेह प्रकृतिलयानां भवति। विदेहः इति कश्चन स्तरः अस्ति। तत्र योगिपुरुषाः देवताः वा तिष्ठन्ति। प्रकृतिलयाः अथवा प्रकृतिलीनाः इति केचित् योगभ्रष्टाः सन्ति। तेषां प्रकृतिलीनः इति व्यवहारः, ते योगभ्रष्टाः। तेषां भवप्रत्ययसमाधिः भवति। व्यासभाष्ये सम्यक् अर्थः अस्ति, समीचीन अर्थः लिखितः अस्ति। विदेहानां नाम देवानां। विदेहानां देवानाम् अर्थात् देहरहितानां, देहवर्जितानां, देह एव नास्ति तेषां, तेषां देवानां भवप्रत्ययः समाधिः भवति। भवः नाम कः अर्थः? जन्म। एतत् बहु सम्यक् अस्ति। आलोचना क्रियते चेत् तस्य गाम्भीर्यं ज्ञायते। वयं तु अत्र मर्त्यलोके तिष्ठामः। अत्र मर्त्यलोके पृथिव्यां वयं तिष्ठामः। तत् कर्मलोकः इत्युच्यते। अत्र कर्मणः सङ्ग्रहः, कर्मणः क्षयः इति कार्यद्वयमपि अत्र पृथिव्यां भवति। किन्तु ऊर्ध्वलोकेषु केवलं कर्मणः अनुभवः अर्थात् क्षयः जायते, कर्मणः अर्जनं सङ्ग्रहः नास्ति। यदा अत्र
अधिकं जपानुष्ठानं ध्यानानुष्ठानं दानम् इत्यादि पुण्यकार्यं करोति, आधिक्येन करोति, तस्य कृते तत् पुण्यकर्म कार्यम् उत्पादयितुं पृथिव्यां न शक्नोति। किमर्थम्? अत्र तथा व्यवस्था नास्ति। उन्नतस्य पुण्यस्य फलार्थं पृथिव्यां व्यवस्था नास्ति। यथा युष्माकं गृहं प्रति नरेन्द्र मोदी आगच्छति चेत् व्यवस्थां सम्यक् कर्तुम् अवकाशः अस्ति वा? भवतां गृहे नास्ति। एवमेव यदि अत्यधिकं पुण्यमस्ति तर्हि तस्य पुण्यस्य फलम् अनुभवितुं योग्यभूमिका अत्र पृथिव्यां नास्ति। तर्हि किं कर्तव्यम्? ऊर्ध्वलोकं प्रति गन्तव्यम्। यस्मिन् लोके तादृशी व्यवस्था अस्ति, एवं एसी स्यात्, फ्लैट् यानं सागच्छति, गृहोपरि एव तिष्ठति फ्लैट् यानं, भूमौ नागच्छति। तादृशी व्यवस्था अस्ति चेत् भवति। यथा इदानीं भारतं प्रति आगतः ट्रम्प् आगतः, इदानीं ट्रम्प् अत्र आगच्छति चेत् अस्माकं व्यवस्था नास्ति, तथा आगन्तुं न शक्नोति सः। अत्र व्यवस्था नास्ति। एवं उन्नतपुण्यस्य अनुभवार्थं भूलोके व्यवस्था, एवं प्लास्टिक् चेर्, एवं चेर् अस्ति चेत् तथा पुण्यफलानुभूतिः न भवति। तदर्थम् ऊर्ध्वलोकः आवश्यकः। तदर्थं व्यवस्था कृता अस्ति ब्रह्मणा, नानालोकाः निर्मिताः। अत्र योगानुष्ठानं कश्चित् कृत्वा योग अनुष्ठानं कृत्वा योगस्य अन्तिमफलं मोक्षः, कैवल्यं यदस्ति तद् अप्राप्य एव यदि सः देहत्यागं प्राप्नोति, मृत्युं प्राप्नोति, तर्हि तस्य का अवस्था इति चेत् सः उषित्वा शाश्वती समा। कृष्णेन उक्तमस्ति खलु, योगभ्रष्टः कीदृशः स्यात् इति तत्र अर्जुनः प्रश्नं करोति खलु। वक्तुमर्हस्य शेषेण संशयस्यास्य चेत्ता न ह्युपपद्यते, न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः। पुण्यकृतां लोकान् तत्र गत्वा शाश्वती बहु दीर्घकालपर्यन्तम् अत्रैव स्थित्वा ततः परं पुनः अत्रैव आगच्छति। अत्र प्राप्तिः कुतः? अत्र प्राप्तिः कुतः इति चेत् अत्र स्टोर् जातमस्ति बहुपुण्यं। बहुपुण्यं स्टोर् अस्ति नाम सः सम्प्रति योगा प्राक्टिस् कर्तुं न शक्नोति। मेडिकल साइंस मध्ये उच्यते ब्लड मध्ये ग्लूकोज आवश्यकं, ताकत् अस्ति अस्माकं, किन्तु ताकत् परिमाणं यदि वर्धितं भवति तर्हि किं भवति? लिवर मध्ये इन्सुलिन् द्वारा किं भवति? लिवर मध्ये एतत् शक्त्यात्मना केवलं 100 ग्राम स्टोर् भवति। एतत् केवलं 400 कैलोरी इति उच्यते। तावत् कार्यं कर्तुं क्षमते। ततोपि अस्ति चेत् किं कुर्मः? ततोपि अस्ति चेत् अधिकं खादामश्चेत् इत्थं भवति अस्माकं ब्लड् मध्ये अधिकं ग्लूकोस् भवति, तदा तत् फैटी एसिड इति उच्यते। फैटी एसिड इन्सुलिन् किं करोति? तत् ग्लूकोस् अंशं फैटी एसिड कृत्वा कन्वर्ट् करोति। तदा सम्यक् एवं भूत्वा बकेट् स्थापितमिव भवति। बकेट् एवं स्थापयतु यथा दृश्यते तथा एवं भवति बकेट् द्वयम्। एक्स्ट्रा स्टोर् भवति। तदा किं भवति? चलच्चित्रे वा कुत्रचित् एक्ट् कर्तुम् इच्छति चेत् न भवति। किं कर्तव्यं? तदा सः डैरेक्टर् कथयति जिम् गत्वा स्लिम् भूत्वा आगच्छतु,
प्राक्टिस् करोति तदा मासत्रयं यावत् प्राक्टिस् करोति, आहारं सर्वं त्यक्त्वा स्लिम् भवति। इदानीम् एक्टिङ्ग् कर्तुम् अवकाशः लभ्यते। एवम् एक्सेस् पुण्यसङ्ग्रहः भवति चेत् गच्छतु, अत्र तिष्ठतु, टैम् वेस्ट्। दर्शने सम्यक् दृश्यते, शाश्वतलो तत्र कालपरि तत्र गत्वा तिष्ठति, टैम् वेस्ट्। बीडिपानं कृत्वा किं करोति? श्रवणे सम्यक् दृश्यते। विदेहाः कालयापनमेव कुर्वन्ति बहुकालपर्यन्तं, बहुसहस्रवर्षपर्यन्तं तिष्ठति, अवकाशो न भवति। तत् पुण्यक्षयः यदा जायते पुनः शुचीनां श्रीमताङ्गेः योगभ्रष्टोऽभिजायते। जनाः न जानन्ति, ऊर्ध्वलोकं गत्वा तिष्ठति, सुखं सुखमिति चिन्तयन्ति, किन्तु यः वस्तुतः मुमुक्षुः अस्ति तस्य कृते ऊर्ध्वलोकप्राप्तिरपि बन्धनं भवति। विदेहाः अत्र एतदस्ति ब्रह्माण्डस्य सीमा, तत्र 13 कोटिनक्षत्राणां वलयः ब्रह्माण्डमित्युच्यते। तत्र ब्रह्माण्डस्य अन्तः अर्थात् अत्र स्वर्गलोकः इति यः अस्ति सः स्वर्गलोकः केवलं कर्मणा प्राप्यते। अश्वमेधयागादि कर्म क्रियते चेत् प्राप्यते, किन्तु ततोपि ऊर्ध्वलोकः तथा सुलभतया न प्राप्यते। ऊर्ध्वलोकान् प्राप्नुवन्ति योगभ्रष्टाः। ते देवतास्वरूपं गृहीत्वा अत्र तिष्ठन्ति नाम अत्र जन्म प्राप्नुवन्ति इत्यर्थः। जन्म प्राप्य ते स्वस्वरूपं विस्मृत्य तिष्ठन्ति, यतोहि असम्प्रज्ञातसमाधिः अयं। जन्म एव असम्प्रज्ञातसमाधिः। कथं टैम् वेस्ट् अस्ति? जन्म एव असम्प्रज्ञातसमाधिः। असम्प्रज्ञातसमाधिम् उत्पादयति तादृशपुण्यकर्म तस्य। सः ब्रह्मांड सावर्ण ब्रह्मांड भित्तेः अन्तः इति लिख्यते व्याख्यानेषु। सावर्ण ब्रह्मांड भित्तेः अन्तः तिष्ठति विदेहः। सावर्ण ब्रह्मांडतः तत् ब्रह्मांड भित्तितः बहिः तत् मूलप्रकृतिः अव्यक्तम् इत्युच्यते अस्माभिः। तत्र अव्यक्ते अपि यः लीनो भवति सः प्रकृतिलीनः। प्रकृतिः मूलप्रकृतिः, गुणसाम्यावस्था। तदपि तस्य जन्म योगभ्रष्टः अतीव उन्नतः अस्ति चेत् मूलप्रकृतौ गत्वा तत्र तिष्ठति। तत् जन्म तस्य जन्म एव सहजतया असम्प्रज्ञातसमाधिः। तस्मात् भवप्रत्ययः जन्मकारणात् आगतः असम्प्रज्ञातसमाधिः, उपायकारणादागतः नास्ति। उपायकारणादागतः असम्प्रज्ञातसमाधिः कैवल्यं प्रति कारणं भवति। जन्मकारणादागतः अयं समाधिः कैवल्यं प्रति कारणं न भवति। तत् इदानीं वदति, ते हि स्वसंस्कारमात्रोपगेन चित्तेन कैवल्यपदम् इव अनुभवन्तः स्वसंस्कार विपाकं तथा जातीयकम् अतिवाहयन्ति। ते नाम विदेहाः। ते स्वसंस्कारमात्रोपगेन चित्तेन, स्वकीयसंस्कारमात्रसहितेन चित्तेन, तत् पुण्यकर्ममात्रसहितेन चित्तेन कैवल्यपदम् इव अनुभवन्तः। कैवल्यपदं यथा तथा। कैवल्यपदं नाम मोक्षावस्था, मोक्षस्थानं। मोक्षस्थानं यथा तथा तादृशं महान्तम् आनन्दं प्राप्नुवन्ति इत्यर्थः। अत्यधिक आनन्दं प्राप्नुवन्ति, निरतिशय सुखं प्राप्नुवन्ति इति वक्तुं कैवल्यपदम् इव अनुभवन्तः स्वसंस्कार विपाकं तथा जातीयकम् अतिवाहयन्ति। स्वसंस्कार विपाकः। विपाकः नाम ज्ञायते वा? कर्मणः फलावस्था, पक्वता। पका हुआ कर्म परिपाकः,
कर्मणः परिपाकः विपाकः। यथा मम रोगः जातः चेत् रोगः कर्मणः विपाकः इत्युच्यते। रोगः कर्मणः परिपक्व अवस्था, तत् सुखदुःखाद्यनुभवः एव विपाकः। विपाकं तथा जातीयकं नाम तादृशं, तादृशमिति अवर्णनीयम् अनिर्वाच्यं किञ्चित्। तत् अतिवाहयन्ति नाम यापयन्ति, अनुभवं कृत्वा तत् यापयन्ति। ततः परमस्ति प्रकृतिलयाः इति। तथा प्रकृतिलयाः, प्रकृतिलयाः नाम अत्र ब्रह्माण्डभित्तेः बहिः मूलप्रकृतौ लीनाः। एतदपि जन्म, जन्म एव तस्य, किन्तु जन्म यदस्ति तत्र स्वाभाविकः असम्प्रज्ञातसमाधिः अस्ति। स्वाभाविकः, स्वाभाविकशब्दस्य अर्थः तत् कर्मफलं तस्य। जन्मकारणात् समाधिः प्राप्तः अस्ति नाम तत् कर्मफलस्वरूपेण समाधिः प्राप्तः। तर्हि कर्मफलरूपेण समाधिः प्राप्तश्चेत् कर्मक्षयः यदा जायते तदा समाधिरपि नष्टो भवति। तस्मात् तादृशसमाधिः मोक्षमार्गः न भवति। पश्यामः, प्रकृतिलयाः साधिकारे चेतसि प्रकृतिलीने कैवल्यपदम् इव अनुभवन्तः। साधिकारे चेतसि प्रकृतिलीने, साधिकारं चेतः चित्तं, चेतः नाम चित्तं, साधिकारं नाम कः अर्थः? सव्यापारं कार्ययुक्तं। किं वक्तुं शक्यते? एक्टिव्, तत् कार्यं कुर्वदेव अस्ति, तत् साधिकारं चित्तं। साधिकारं चित्तं यदा प्रकृतिलीनं भवति तदा कैवल्यपदम् इव अनुभवन्तः। तथा सर्वासां चित्तवृत्तीनां निरोधः यदा जायते तदा किं भवति? चित्तं प्रकृतिलीनमेव भवति। यावत् न पुनरावर्तते अधिकारवशात् चित्तम् इति। अधिकारः नाम चित्तस्य कार्यं, चित्तस्य कार्यकारणात् चित्तं यावत् पर्यन्तं बहिः नागच्छति तावत् पर्यन्तं कैवल्यपदवत् मूलप्रकृतिम् अनुभवति अयं प्रकृतिलीनः योगिपुरुषः। तस्य तत्र स्वाभाविकः असम्प्रज्ञातसमाधिः तिष्ठति। स्वाभाविकः अयं समाधिः मोक्षस्य साहाय्यं न करोति। तस्मादेवं वदति कैवल्यपदम् इव अनुभवन्ति यावत् न पुनरावर्तते अधिकारवशात् चित्तम् इति। इति बहुत्र भाष्ये अस्ति। सर्वत्र इति नावश्यकमस्ति, सर्वत्र तु नावश्यकं, क्वचित् स्थले तु आवश्यकमस्ति। बहुत्र इति वदति। फ्री लभ्यते चेत्, टैक्स् नास्ति, फ्री अस्ति इति करोति। टैक्स् अस्ति इति भवति चेत् न वदति, आलोचयति। एवं उपाय भवप्रत्यय समाधिः विदेह प्रकृतिलयानां भवति। एते पुनः तस्य कर्मफलस्य क्षयः यदा जायते तदा अत्रैव आगच्छन्ति। अतः क्षीणे पुण्ये मर्त्यलोकं विशन्ति इति यदस्ति तत् एतत् सर्वं वर्णयति। क्षीणे पुण्ये मर्त्यलोकं विशन्ति। मर्त्यलोके कर्मसङ्ग्रहः अप्यस्ति, कर्मणः क्षयः इति, एतद्द्वयमप्यस्ति। किन्तु एतद् भिन्नलोके कुत्रापि कर्मसङ्ग्रहः नास्ति, कर्मणः नाशमात्रम् अस्ति। अर्थात् कर्मणः अनुभवार्थं, केवलं भोगार्थम् अत्र लोकाः शरीराणि वा सन्ति। तस्मात् मानव जन्म एव श्रेष्ठम् इत्युच्यते शास्त्रेषु। मानव जन्मवत् अन्यजन्म नास्ति। किमर्थमिति चेत् कर्मचक्रात् बहिः गन्तुम् अत्र द्वारमस्ति। मानवदेहे द्वारमस्ति, अन्यस्मिन् देहे द्वारं नास्ति। बह्व्यः सन्ति पुरसृष्टाः तासां मे
पौरुषी प्रिया तत्र मां मृगयन्त्यद्धा इति भागवते कृष्णः वदति उद्धवं प्रति। मया अनेके देहाः शरीराणि निर्मितानि, बह्व्यः सन्ति पुरः, पूः पुरौ पुरः, पूः नाम शरीरं, बह्व्यः सन्ति पुरः सृष्टाः, तासां मे पौरुषी प्रिया। मानवदेहः मम इष्टः। कैश्चिज्जनैः पौरुषदेहः नाम पुरुषदेहः इत्यपि उच्यते। शंकराचार्यैः उक्तमस्ति जन्तूनां नरजन्म दुर्लभमतः पुंस्त्वम् अतः पुंस्त्वम् इति उक्तमस्ति। पुरुषजन्म अधिकतया सम्यक्, तो स्त्री जन्मनि तथा नाडी सम्यक् न भवति। नाडी व्यवस्था यदि सम्यक् न भवति तर्हि सम्यक् न भवति। यथा अस्माकं तत्र वयर् मध्ये लूस् कनेक्षन् इत्येवं भवति चेत् सम्यक् न भवति, तत्र गत्वा पुनः एवमेवं करोति। स्त्रीणां देहे गर्भकोशः तिष्ठति, यत्र गर्भभागः तिष्ठति, यूट्रस् इति उच्यते। तत्कारणेन नाडीनां सम्यक् व्यवस्था नास्ति, तत्र नाडी एवम् एवं क्रॉस् कृत्वा गच्छति, सैड् सम्यक् व्यवस्था नास्ति। अत एव स्त्रीणाम् आलोचनसामर्थ्यम् अधिकं नास्ति। केषाञ्चित् दुःखं भवति चेत् किमपि कर्तुं न शक्यते। क्वचित् मध्ये मध्ये सम्यक् आलोचनं कर्तुं पारयति काचित्, किन्तु अपवादं दृष्ट्वा नियमः कर्तुं न शक्यते। अपवादः अन्यः, मेजॉरिटी तत् प्रधानम्। संसारः नाम कीदृशः अस्ति? संसारः महिलानां, कुटुम्बं समाजः इत्येतत् सर्वं महिलानाम् अस्ति। तत् स्त्रीजीवनं, संसारः नाम तत् स्त्रीजीवनम् अस्ति। तत्र स्त्रीजीवने पुरुषः गेस्ट् भवति। पुरुषस्य दुःखं भवति चेत् किमपि कर्तुं न शक्यते। अन्ततः स्वारी इति वक्तुं शक्यं। पुरुषः गेस्ट् अस्ति। आलोचयन्तु, कुटुम्बे पुत्राः, पुत्र्यः, पौत्राः, अन्ये बान्धवाः ये स्युः कुटुम्बे अपि च तत् सम्बन्धेन च अन्येन ये स्युः, तेषां मुख्यतया सम्बन्धः गृहिण्या साकं भवति, मात्रा साकं भवति। आलोचयन्तु, एतदेव जीवनं प्राणिनामप्यस्ति। प्राणिनां मध्ये, प्राणिनां चित्ते मम पिता कः इति बुद्धिर्नास्ति, माता का इति बुद्धिः अस्ति। आलोचयतु। बालानामपि तथा। पिता गृहे नास्ति चेत् किमपि न भवति, नष्टं किमपि नास्ति, सर्वं सम्यक्। माता नास्ति चेत् टेन्शन्, 5 मिनिट् माता नास्ति चेत् बालानां टेन्शन् भवति। संसारः नाम तत् स्त्रीजीवनं, तत्र पुरुषः गेस्ट् एवं गच्छति पुनः आगच्छति। अतिथिः सः, अतिथित्वं रक्षेत्। यदि तत्र भागग्रहणं करोति तर्हि पतति। अतिथिः एव सः। तस्मात् किम् अस्ति? महिलानां बुद्धिः सृष्ट्यर्थं, प्रजनार्थं स्त्रियः सृष्टाः, सन्तानार्थं च मानवाः इति मनुस्मृतमस्ति। संसारार्थमेव स्त्रियः सृष्टाः, किन्तु संसारे केवलं बीजस्थापनार्थं पुरुषाः सृष्टाः। बीजस्थापनानन्तरं कार्यं नास्ति। आलोचयन्तु, कुटुम्बस्य व्यवस्थार्थं यत् वस्तु द्रव्यमावश्यकं तत् आनीय पुरुषः स्थापयति। तस्य शेर् करणं यदस्ति तत् स्त्रीकार्यं, वितरणकार्यं तत् स्त्रीकार्यमस्ति। तस्मात् स्त्रीणां बुद्धिः कीदृशी अस्ति?
यदा संतानः जायते, तुलसी वृक्षः ज्ञायते खलु भवद्भिः, तुलसी वृक्षः, तुलसी वृक्षे बीजं यदा उत्पन्नं भवति तदा वृक्षः नश्यति, म्रियते। बीजं यदा किञ्चित् उद्बध्यते तदा बीजस्य कर्तनं कर्तव्यमेव। मञ्जरी इत्युक्ते धान्यमञ्जरी, मञ्जरी कर्तनं कर्तव्यं, तदा दीर्घकालं तिष्ठति वृक्षः। यदि तत् बीजं तिष्ठति दीर्घकालं तदा शीघ्रं सः नश्य, अर्थात् बीजोत्पत्तिरेव तस्य परमं फलं, परमकार्यं समाप्तं, तदा म्रियते वृक्षः। स्त्रियः तथा पूर्वम् अभ्यासः क्रियते, अभ्यासाधिक्येन कण्ठपाठेन भवति, कण्ठपाठं कृत्वा परीक्षां लिखति, परीक्षायाम् अधिक अङ्कः भवति, अधिकजनाः उत्तीर्णाः स्त्रीषु। किन्तु स्त्रीणां मध्ये कति स्त्रियः विज्ञानक्षेत्रे, गणितक्षेत्रे, शास्त्रक्षेत्रे, अन्यक्षेत्रे कति स्त्रियः नूतन आविष्कारं कृतवत्यः? श्रूयन्ते वा? प्राचीनकालात् न श्रूयते। वाक्यमुच्यते गार्गी इति कथयति, एकशब्दं स्वीकृत्य कलहं न करोतु। अपरं कदाचित् आलोच मैत्रेयी तथा न कथयतु। अरे द्वित्राणि नामानि स्वीकृत्य भवान् नियमं न करोतु। किमर्थं? स्त्रीणां बुद्धेः कार्यप्रवृत्तिसामर्थ्यं सन्तानप्राप्तेः परं नश्यति। पुरुषः न तथा, पुरुषस्य तथा न भवति। सः नूतन आविष्कारार्थं गच्छति। स्त्री स्वक्षेत्रं लिमिट् कर्तुम् इच्छति, पुरुषः अनलिमिटेड कर्तुम् इच्छति। अयं पुरुषस्य स्वभावः। एकं जोक् अस्ति, कश्चित् परिणयं कृतवान्, परिणयः जातः, सम्यक् चॉइस् कृत्वा मया कन्या स्वीकृता तस्य मनसि आसीत्। एकमासानन्तरम् अन्यत्र कुत्र प्रोग्राम् कृते गतवान्, तदा तत्र नाना युवतयः आगताः। तद् अरे मम विवाहकाले एताः, मम विवाहात् पूर्वम् एताः मया न दृष्टाः, कुत्र आसन् एताः? पुरुषः स्वक्षेत्रं लिमिट् कर्तुं न इच्छति, सः टेस्ट् पश्यति, नेक्स्ट् गच्छति, पश्यति, गच्छति। अत एव सः प्रकृतौ बद्धो न भवति। स्त्री न तथा, स्त्री बद्धा भवति। एतदालोचयन्तु। तस्मात् युवती सम्यक् अस्ति, एवं न चिन्तयन्तु। एतत् कारणात् यदा सन्तानलाभः जातः, स्त्रीणां बुद्धिशक्ति तत्रैव लग्ना, परिमिता, लिमिटेड भवति। तत् नूतन अर्थ आविष्कारार्थम् इच्छामेव न करोति, अभिरुचिरेव न तिष्ठति। महिला संघे प्रतिपादयति ताः नाङ्गीकुर्वन्ति, किन्तु वस्तुस्थितिः